अत्रिणा पूजितं लिंगं भक्ताभीष्टप्रदायकं वंदेहं शिवशैलेशं पिंडिकाषोडशान्वितं चतुर्भुजां विशालाक्षीं जपाकुसुमभासुरां वंदे परमकल्याणी वागर्थप्रतिपत्तये। ओम परमकल्याणी समेत श्री शिवशैलनाथ परब्रह्मणे नमः। श्री शिवशैल महात्म्ये घटना नदी महात्म्यम् अथ प्रथमोऽध्यायः। अस्ति त्रैलोक्य विख्यातं नैमिषारण्य संज्ञितं ऋषीणां दीर्घतपसां स्थानं वै दीर्घसत्रिणां तत्रैकदा समासीनं सूतं पौराणिकोत्तमं शौनकाद्य महात्मानः पप्रच्छुरिदमादरात्। सूतसूत महाप्राज्ञ सर्वशास्त्र विशारद इच्छामोहि वयं श्रोतुं शिवक्षेत्रस्य वैभवं पुरा संकीर्त्यमानेषु शिवक्षेत्रेषु सर्वशः संक्षेपाच्छिवशैलस्य माहात्म्यं चापि वर्णितं तदद्य विस्तराच्छ्रोतुं परं कौतूहलं हिनः। शिवशैले महापुण्ये ह्यत्रिणाध्युषिते पुरा आविरासीद्यथा शंभुः लिंगरूपी सदाशिवः कथं कैलासशिखरं रम्यं हित्वा पशंकरः केनैव हेतुना तत्र सान्निध्यं कुरुते सदा। शिवशैलमिति ख्यातिं केन वा प्रतिपद्यते त्रिकुहुटाचलमित्येवं कथितो मुनिपुङ्गवैः। पुरस्ताच्छिवशैलस्य देशे पश्चिमदिङ्मुखः शिवः परमकल्याणी नायको रमते सदा। मलयस्योत्तरे देशे घटना दक्षिणे तटे परीतः पार्षदैः सर्वैः कल्याणीं च रमन् सदा। इति संग्रहतः प्रोक्तं विस्तराद्वक्तुमर्हसि इति संप्रश्नसंहृष्टः सूतः पौराणिकोत्तमः। मुनीनां दीर्घतपसां मनसा श्लाघजन्वचः नत्वा चतुर्मुखं विष्णुं रुद्रं विघ्नेश्वरं गुहं सरस्वतीं गुरुं व्यासं शिष्यानन्दाब्जभास्करं कल्याणीशं कलिमलहरं कामकालांतकघ्नं कामक्रोधाद्यरिगणजयी चित्तसौधाधिवासं कल्याणाद्रिग्रथितधनुषं शक्रमुख्यामरेड्यं श्रीशैलेशं शिवंकरमहं नौमि तत्त्वार्थसिद्ध्यै। एवं परमकल्याणी नायकं हर्षनिर्भरः प्रणम्य शिवशैलेशं कल्याणी सहितं प्रभुं शिवशैलाभिधस्यैव शिवक्षेत्रोत्तमस्य च महिमानं प्रकर्षेण वर्णयन्निदमब्रवीत्। सूत उवाच साधु पृष्टं महाभागाः भवद्भिर्लोकमङ्गलं शिवशैलस्य माहात्म्यं यन्मत्तः श्रोतुमिच्छथ। कल्याणीशकथा प्रश्नः पुण्यः परमशोभनः संसारतारकश्चैव सर्वाभीष्टप्रदायकः। कल्याणीनायकः शम्भुः शिवशैलेश इत्ययं मनुस्त्रिवर्गफलदस्त्रैलोक्याकर्षणक्षमः। स वेदाकारपूर्वो वै चतुर्वर्गफलप्रदः शम्भुः परमकल्याणी नायको त्रिषु पूजितः। इति नामत्रयं जप्त्वा मुक्तिस्यान्नात्र संशयः शिवः परमकल्याणी नायकोऽन्तकमर्दनः। गङ्गाधरो विरूपाक्षः कपर्दी शशिभूषणः पश्चिमद्वारनिलयो घटनातीरभूषणः।
अत्रिपूजित पादाब्जयुगलो नीललोहितः गोरक्षलक्षितश्चैव नामद्वादशकम्बुधाः नामान्येतानि पुण्यानि शैलनाथस्य नित्यशः त्रिसन्ध्यं यः पठेद्विद्वान् जीवन्मुक्तो भविष्यति शिवक्षेत्राधिराजोऽयं पश्चिमद्वारमण्डितः शिवशैलाभिधो नित्यो घटनातीरमण्डितः नदीनां च यथा गंगा यथा विष्णुर्दिवौकसां गृहस्थानां वसिष्ठश्च स्त्रीणां यद्वदरुन्धती मन्त्राणां प्रणवो यद्वादानामभयं यथा पक्षीणां गरुडो यद्वा लोहानां काञ्चनं यथा अश्वत्थशाखिनां यद्वा मृगाणां पशुवद्वरः ईश्वराणां यथा शम्भुस्तथा क्षेत्रोत्तमो ह्ययम् एकरात्रोषितस्तस्मिन् शिवशैले शिवप्रदे अतिपापप्रसक्तोऽपि मुच्यते सर्वकिल्बिषैः किमत्र बहुनोक्तेन शिवशैलसमं नहि शिवक्षेत्रं द्विजश्रेष्ठास्तस्मात् सर्वोत्तमं स्मृतम् चतुर्दश्यामथाष्टम्यां पौर्णमास्यां विधुक्षये अजनद्वितये चैव ग्रहणे चन्द्रसूर्ययोः विषुवे विष्णुपद्याञ्च षडशीत्यां द्विजोत्तमाः यस्नात्वा घटना नद्यां विधिवन्मन्त्रपूर्वकं सन्तर्प्य पितृदेवर्षीन् साक्षतैः सतिलैर्जलैः ससर्वैर्मुच्यते क्षिप्रं ज्ञानाज्ञानकृतैरघैः पश्येत् स्वजम्भुलिङ्गस्थं शिवशैलेशमव्ययं पश्चिमाभिमुखं श्रीमत्पिण्डिकाषोडशान्वितं तथा परमकल्याणीमम्बां त्रैलोक्यनायिकां चतुर्भुजां विशालाक्षीं देवीं पश्चिमदिङ्मुखाम् पाशाङ्कुशभजवरैर्विलसद्बाहुपल्लवां भास्वज्जपाप्रसूनाभां राकेन्दुसदृशाननां विद्युत्पुञ्जनिभां तन्वीं मनोनयननन्दिनीं बालेन्दुशेखरां स्निग्धां नीलकुञ्चितमूर्धजां भृङ्गसङ्घातरुचिरनीलालकविराजितां विलसन्मणिविद्योतमुखमण्डलविभ्रमां नवकुङ्कुमपङ्काङ्ककपोलतलदर्पणां मधुरस्मितविभ्राजदरुणाधरपल्लवां कम्बुग्रीवां शिवामुद्यत्कुचपङ्कजकुड्मलां सकृन्नत्वा च दृष्ट्वा च देवीं त्रिभुवनेश्वरीं मर्त्योः मर्त्यत्वमाप्नोति नात्र कार्याविचारण कल्याणवरदां देवीं कल्याणीं नित्यमेव हि त्रिसन्ध्यं यस्तु वेदानां स सर्वान् लभते प्सितान् किमत्र बहुनोक्तेन सत्यं सत्यं वदाम्यहं शिवशैलसमं क्षेत्रं नास्ति नास्ति मुनीश्वराः यत्र साम्बो महादेवो विधिविष्णुवादिपूजितः अत्रैरनुग्रहार्थं वै सान्निध्यं कुरुते सदा शिवशैलेश्वरस्येव तथा रामेश्वरस्य च वह्नीश्वरस्य देवस्य पापनाशेश्वरस्य च मध्यदेशोऽयमतुलः पञ्चक्रोश इतीरितः अत्र वासी जनः कश्चिन्म्रियते यत्र कुत्रचित् सोऽपि रुद्रप्रसादेन शिवरूपं व्रजेत् ध्रुवं तत्र जप्तं हुतं दत्तं तप्तं च मुनिपुङ्गवाः अक्षय्यं परमाप्नोति नात्र कार्याविचारणा न तत्र सुखमाप्नोति मृषावादीषठः पुमान् नास्ति कश्चित् कृतघ्नश्च गुरुद्रोही च निर्घृणः भूतद्रोही च सततं नैव सौख्यमवाप्नुयात् तत्रत्यानां विशेषेण पापे बुद्धिर्न जायते पञ्चयोजनमात्रं तु शिवशैलस्य सर्वतः
पुण्यं पवित्रमतुलं कैलासाचल सन्निभं ये तत्र मर्त्या सर्वे च अमर्त्या नात्र संशयः मासमात्रं तु निवसन् शिवशैलेश सन्निधौ शैवं पदमवाप्नोति किं पुनः सर्वदा वसन् शिवशैलेशलिङ्गं तु पूजयेद्यस्तु देशिकः आगमोक्तेन विधिना शिवदीक्षापरो द्विजः स एव शिवशैलेशः पूजनीयः प्रयत्नतः शिवशैलस्थलस्यास्य जीर्णोद्धारं करोति यः सर्वे मनोरथास्तस्य करस्थानात्र संशयः शिवशैलेशलिङ्गस्य यस्तु पूजा प्रवर्तकः तस्याचिरात् भविष्यन्ति अष्टैश्वर्यसमृद्धयः सत्यं ब्रवीमि मुनजः शिवशैलनाथमाहात्म्यवर्णनविधावसमर्थ एव शेषोऽपि वक्त्रनिकरैरुपसेविताङ्घ्रिरस्मद्वजं कथममुष्य हि वर्णयेत् य इदमनुशृणोति विप्रवर्यः पठति निरन्तरमन्वहं मुनीन्द्राः स भवति सततं सुपुण्यकामः धनविभवैरखिलैः समस्तवन्द्यः इति श्रीब्रह्माण्डपुराणे शिवरहस्यखण्डे शिवशैलमाहात्म्ये प्रथमोऽध्यायः ॐ